श्रीगणेशाय नमः। प्रातस्मरामि ललितावदनारविन्दं बिम्बाधरं पृथुलमौक्तिकशोभिलासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्या मन्दस्मितं मृगमदोज्ज्वलफालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्लीं रत्नाङ्गुलीयलसदङ्गुलिपल्लवाढ्यां माणिक्यहेमवलयाङ्गदशोभमानां पुण्ड्रेषु चापकुसुमेषु सृणिर्दधानाम् प्रातर्नमामि ललिता चरणारविन्दम् भक्तेष्टदाननिरतं भवसिन्धुपोतम् पद्मासनादिसुरगायकसेवनीयम् पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्याम् प्रातस्तु मे पराशिवां ललितां भवानीं त्रय्यन्तवेद्यविभवां करुणालवद्यां विश्वस्य सृष्टिविलयं स्थितिहेतुभूता विश्वेश्वरीं निगमवाङ्मनसातिदूरा प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यश्लोकपञ्चकमिदं ललिताम्बिकाया सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्ति यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः देवाय तस्मै नमः
देवाय तस्मै नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नर्मदायै नमो प्रातः, नर्मदायै नमो निशि। नमस्ते नर्मदे देवी, त्राहि मां भवसागरात्। ॐ शान्ति शान्ति।